ॐ तत्सत्। श्री गणेशाय नमः। श्रीमद्भागवत महापुराणं प्रथमः स्कन्धः प्रथमोऽध्यायः। ॐ नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञः स्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मः प्रोजितकैतवोऽत्र परमो निर्मत्सराणां सतां विद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सत्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नैमिषे निमिषक्षेत्रे ऋषयः शौनकादयः सत्रं स्वर्गाय लोकाय सहस्रसममासत। त एकदा तु मुनयः प्रातर्हुताग्नयः सत्कृतं सूतमासीनां प्रपच्युरिदमादरात्। ऋषयः ऊचुः त्वया खलु पुराणानि सेतिहासानि चानघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि यान्युत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूत परावरविदो विदुः। वेत्थ त्वं सौम्य तत्सर्वं तत्त्वतस्तदनुग्रहात् ब्रूयुः स्निग्धस्य शिष्यस्य गुरुवो गुह्यमप्युत। तत्र तत्राञ्जसायुष्मन् भवता यद्विनिश्चितं पुंसामेकान्ततः श्रेयस्तन्नः शंसितुमर्हसि। प्रायेणाल्पायुषः सभ्या कलावस्मिन् युगे जनाः मन्दः सुमन्दमतयो मन्दभाग्याह्युपद्रुतः। भूरिणि भूरि कर्माणि श्रोतव्यानि विभागशः। अतः साधोऽत्र यत्सारं समुद्धृत्य मनीषया ब्रूहि नः श्रद्दधानानां येनात्मा सम्प्रसीदति। सूत जानासि भद्रं ते भगवान् सात्वतां पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया। तन्नः शुश्रूष्माणानामर्हस्याङ्गानुवर्णितुं यस्यावतारो भूतानां क्षेमाय च भवाय च। आपन्नः संसृतिं घोरां यन्नाम विवशो गृणन् ततः सद्यो विमुच्येत यद्युभेति स्वयं भयं। यत्पादसंश्रयः सूत मुनयः प्रशमायनाः सद्यः पुनन्त्युपस्पृष्टः स्वरधुन्यापोऽनुसेवया। को वा भगवतस्तस्य पुण्यश्लोकेड्यकर्मणः शुद्धिकामो नाशृणु यादश्यः कलिमलापहम्। तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहि न श्रद्दधानानां लीलया दधतः कलाः। अथाख्याहि हरेर्धीमन् नवतार कथाः शुभाः लीला विदधतः स्वेरमीश्वरस्यात्ममायया। वयं तु न वितृप्याम उत्तमश्लोकविक्रमे यच्छृण्वतां रसज्ञानां स्वादु स्वादु पदे पदे। कृतवान् किल वीर्याणि सह रामेण केशवः अतिव्रत्यानि भगवान् गूढः कपटमानुषः। कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीना दीर्घसत्रेण। कथायां सक्षणा हरेः। त्वं नः सन्दर्शितो धात्रा दुस्तरं विस्तीर्षतां कलिं सत्त्वहरं पुंसां कर्णधार इवार्णवम्। ब्रूहि योगेश्वरे कृष्णे ब्राह्मणे धर्मवर्मणि स्वां काष्ठां मधुनोपेते धर्मः कं शरणं गतः।